ॐ अग्निमिळे पुरोहितम् यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम् तपते व्रतं चरिष्यामि तश्च केयं तन्मेराद्यता इदमहं मृता सत्यमुपमि नमः च मयो च नमः शय च मयस्कराय च नमः शिवाय च शिवतराय च यं ब्रह्मा वरुणेन्द्र रुद्रमरुत स्तूमन्ति दे वैस्तवेदै साङ्गपदक्रमोपनिषदे गायन्तीयं सामुदा ध्यानावस्थिततद्गते न मनसा पश्यन्तियं योगिनो यस्यान्तं न विदोसुरासुरगणा देवायतस्मै नमः देवाय तस्मै नमः भयानां भयं भीषणं भीषणानां गतिः प्राणिनां पावनं पावनानां महौश्चैपदानां नियन्तृत्वमेकं परेषां परं रक्षकं रक्षकानाम् परेषां परं रक्षकं वयं त्वां स्मरामो वयं वं भजामो वयं त्वां, त्वां जगत्साक्षिरूपं नमामः सदेकं निधानं निरालं बमीशम्बोधिपोतं भवाम्बोधिपोतं शरणं व्रजाम